ते सूर्यहा देवे मसक्षुरा ददम तद्दिवसो विपन्नमो जातुवादुं ससमिन्दते मिश्रो या परमं Channo astut vivade, sanchatuspade, om shanti shanti shanti. Sahasra seta purushah, sahasraksha sahasrapat, sabhumim vishnato vidvat, atyadishtat shangulam, purushahe namun sarvamun, yad bhutam yad sabhavyam, तिरोहते एतावानस्य महिमा अदो जायं दुष्ट पुरुषः पादो अस्य विश्वभूतानि त्रिपादस्य मृतं दिवि पिबा दुर्वा उदे पुरुषः पादो अस्य हाभमा पुनः ततो विश्वं जग्रामत् शासनानशने अभिः